पुनरपि दोषः उच्यते। उक्त एव अयं दोषः। किञ्च कृतिवाच्यत्वे रथो गच्छति इत्यादौ आश्रये लक्षणास्वीकारे गौरवापत्तिः। पूर्वमेव उक्तं तत्र आश्रये व्यापारे वा लक्षणा स्वीक्रियते, तथा च गमनानुकूलव्यापारवान् रथः इति गमन आश्रयवान् रथः इति वा तत्र अर्थः इति उक्तम्। एवं लक्षणस्वीकारे गौरवं कृतिः आख्यातार्थः इत्युक्तौ रथः गच्छति इत्यादौ लक्षणा स्वीकर्तव्या इति गौरवम्। अभिहित अनभिहितत्व व्यवस्था उच्छेदापत्तिश्च। अभिहित अनभिहितत्व व्यवस्था उच्छेदापत्तिः एषः दोषः बहुत्र उच्यते। तत्र कारकप्रकरणे सर्वत्र कर्मणि द्वितीया, कर्तृकरणयोः तृतीया इत्यादि सर्वत्रापि अनभिहिते इति अनुवर्तते। अनभिहिते इति अधिकारः, अतः अनभिहिते कर्मणि द्वितीया स्यात्, अनभिहिते कर्तरि तृतीया स्यात् इत्याद्यर्थः अत्र भवति। देवदत्तः पचति इत्युच्यते। देवदत्तः पचति, तत्र पचति इति ति इति आख्यातप्रत्ययः तिप् प्रत्ययः। तस्य अर्थः कर्ता। तस्य अर्थः कर्ता इत्यतः अत्र कर्ता अभिहितः। कर्तुः अभिहितत्वात् कर्तृकरणयोस्तृतीया इति सूत्रेण तृतीया न भवति। देवदत्तः पचति इति प्रथमेव भवति इति व्यवस्था। तद्वत् देवदत्तेन पच्यते इत्यत्र पच्यते इति तङ् आत्मनेपदक्रिया। तेन आत्मनेपदप्रत्ययेन कर्म अभिहितः भवति। कर्म अभिहितं भवति इत्यतः देवदत्तेन पच्यते इत्यत्र देवदत्तेन तण्डुलः पच्यते। देवदत्तेन तण्डुलः पच्यते इत्यत्र तण्डुलं कर्म अभिहितः। अतः तत्र कर्मणः अभिहितत्वात् कर्मणि द्वितीया न भवति, तण्डुलः इति प्रथमेव भवति। उभयत्रापि देवदत्तेन तण्डुलः पच्यते इत्यत्र देवदत्तस्य अभिहितत्वं नास्ति। देवदत्तः अनभिहितः, अतः तत्र तृतीया भवति। देवदत्तः तण्डुलं पचति इत्यत्र तण्डुलस्य कर्मत्वं न अभिहितम्, अतः तत्र तण्डुलशब्दात् द्वितीया च भवति इत्येतादृशा व्यवस्था। तथा च कीदृशा व्यवस्था तत्र वक्तव्या, यत् तिबादिप्रत्ययानां कर्ता कर्म च अर्थः। यत्र प्रत्ययेन कर्ता अभिहितः तत्र कर्तरि तृतीया न भवति, कर्तरि प्रथमेव भवति। अतः देवदत्तः पचति इत्यत्र देवदत्तः तण्डुलं पचति इत्यत्र देवदत्तः इति प्रथमा भवति। तत्र तण्डुलस्य कर्मत्वं न अभिहितं। पचति इति परस्मैपदप्रत्ययेन तत्र कर्तुः एव अभिधानं, कर्मणः अभिधानं नास्ति। कर्मणः अभिधान अभावात् कर्मणि द्वितीया भवति, तण्डुलं पचति इति। देवदत्तेन तण्डुलः पच्यते इत्यत्र तु पच्यते इति आत्मनेपदप्रत्ययेन तङ् कर्म उक्तः। कर्म उक्तः, न तु कर्ता उक्तः। कर्म उक्तः, तण्डुलस्य कर्मत्वम् उक्तम्। अतः तण्डुलशब्दात् द्वितीया न भवति, तण्डुलः पच्यते। देवदत्तस्य कर्तृत्वं तु न उक्तं, तङ् कर्तृत्वं न उक्तम्, अतः देवदत्तशब्दात् तृतीया च भवति इति अभिहित अनभिहितव्यवस्था वर्तते। तस्या व्यवस्थायाः उच्छेदापत्तिः इति। कथमुच्छेदापत्तिः? अत्र तिङाम् अर्थः किमित्युच्यते? कर्तृत्वं। तिङां कर्तृत्वं नास्ति, तिङर्थः न कर्ता। तिङर्थस्य कर्तृत्व अभावात् देवदत्तः पचति, देवदत्तः तण्डुलं पचति इत्युक्तौ ति इति प्रत्ययेन कर्तुः अभिधानं भवति इति वक्तुं न शक्यते।
एवं देवदत्तेन तण्डुलः पच्यते इत्यत्र पच्यते इति तङ कर्मणः तण्डुलस्य कर्मत्वम् अभिहितम् इत्यपि वक्तुं न शक्यते. कुतः? तिङ् प्रत्ययस्य इदानीं कर्तृत्वं नास्ति. तिङ् प्रत्ययस्य कर्तृत्वं नास्ति इत्यतः कर्तार्थः न भवति इत्यतः तत्र अभिधान अनभिधानव्यवस्था न सम्पद्यते इति दोषः. तत्र नैयायिकाः एवं ब्रूयुः. न च अनभिहिते इति सूत्रस्थ अनभिहितसङ्ख्याके इत्यर्थवर्णनम् इति वाच्यं कृत्तथितसमासैः सङ्ख्याभिधानस्य अप्रसिद्धत्वात्. नैयायिकाः एवं ब्रूयुः. तत्र द्वेकयोर्द्वचनेकवचने बहुषु बहुवचनम् अनभिहिते इत्यादि सूत्राणां कर्तृकर्मणोः कर्मणि द्वितीया कर्तृकर्मणोस्तृतीया इति सूत्राभ्यां इत्यादि सूत्रैः सह एकवाक्यतया अर्थबोधः. द्वेकयोर्द्विवचनेकवचने बहुषु बहुवचनम् अत्र इदानीम् अनभिहिते इति त्रयाणां सूत्राणां कर्मणि द्वितीया कर्तृकरणयोस्तृतीया इत्यादि कारकविधायकैः सूत्रैः सह विभक्तिविधायकैः सूत्रैः सह एकवाक्यता अस्तु. तथा च कर्तरि या संख्या तस्य अभिधाने इति सूत्रार्थः स्यात्. तत्र कर्तृकरणयोः तृतीया इत्यत्र अनभिहिते इत्यनुवर्तमानेऽपि अनभिहितत्वं संख्यायाः एव. संख्यायाः अनभिहितत्वे तृतीया, संख्यायाः अभिहितत्वे तु तृतीया न भवति. संख्यायाः अनभिहितत्वे तृतीया स्यात्. संख्यायाः कर्तृगतसंख्यायाः अनभिहितत्वे तृतीया स्यात्. कर्तृगतसंख्यायाः अभिहितत्वे तु तृतीया न स्यात्, प्रथमेव भवति. देवदत्तः तण्डुलं पचति इत्यत्र पचति इति एकत्वसंख्या ति इति प्रत्ययेन उक्तः. पचति इत्यत्र एकत्वसंख्या पचति इत्यनेन कर्तृगत एकत्वसंख्या उक्ता भवति. अतः तत्र तृतीया न भवति, प्रथमेव भवति. एवं देवदत्तेन तण्डुलः पच्यते इत्यत्रापि पच्यते इति एकवचनप्रत्ययेन तण्डुलगतसंख्या अभिहिता. अतः संख्यायाः अभिहितत्वात् उभयत्रापि प्रथमा भवति. संख्यायाः अनभिहितत्वे एव किं भवति? तृतीया, प्रथमा, तृतीया इत्यादिकं तृतीया द्वितीयादिकं भवति. इति चेत् अत्र अभिधानं च प्रायेण तिङ् कृत् तद्धितसमासैः इत्युच्यते. तत्र तिङ् विषये एव संख्यायाः अभिहितत्वम् अनभिहितत्वं वा वक्तुं शक्यते. कुतः? तिङ् प्रत्ययस्य कर्ता कर्म संख्या कालः च अर्थः. अतः तिङ् प्रत्ययस्य कालः अर्थः इत्यतः तिङ् प्रत्ययविषये संख्या प्रत्ययेन अभिहितः इति वक्तुं शक्यते. कृत् तद्धितसमास इत्यादीनां विषये तु तेषां संख्या अर्थत्वं नास्ति इत्यतः संख्यायाः तत्र अर्थबोधकत्वं नास्ति इत्यतः तत्र किं वक्तुं न शक्यते? संख्याबोधकत्वं प्रत्ययेन संख्याबोधकत्वं संख्याभिहितः संख्या अनभिहितः इति वक्तुं न शक्यते इति अयमपि अभिप्रायः न युक्तः. एवञ्च कोऽपि दोषः भवत्येव अभिहित अनभिहित व्यवस्था न सिद्ध्यति इति दोषोऽपि वर्तते एव. किञ्च यत्नोऽपि व्यापारसामान्यं धातुत एव लभ्यते. अयमपि अभिप्रायः उक्तः. इदानीम् उच्यते कृतिः वस्तुतः न प्रत्ययस्य अर्थः इति. कृतिः न तिङ् प्रत्ययस्य अर्थः. कुतः?
തസ്യ ധാത്വർത്ഥേനൈവ ഗതത്വാത് ധാത്വർത്ഥ ഏവ തത്ര ഭവതി. കുതഃ? കൃതിഃ നാമ യത്നഃ. യത്നഃ കൃതിഃ ച വ്യാപാരസാമാന്യ ഏവ ഇതി ഭാഷ്യകാരേണ ഉക്തം. തഥാ പൂർവം വിവൃതം ഭവതി. കൃതിഃ യത്നഃ ച വ്യാപാരസാമാന്യമേവ ഭവതി ഇത്യുക്തം. കുത്ര ഉക്തം? കാരകേ ഇതി സൂത്രേ സ്ഥാലിസ്ഥേ യത്നേ പചിനാ കഥ്യമാനെ സ്ഥാലീഭജതി ഇതി പ്രയോഗः ഭവതി ഇത്യുക്തം. സ്ഥാലീസേ യത്നേ കൃതിന സ്ഥാലിസ്ഥേ യത്നേ പചിന കഥ്യമാനെ സ്ഥാലീഭജതി ഇതി പ്രയോഗः. തത്ര സ്ഥാലീ നാമ അചേതന. തസ്മിൻ കൃതിത്വം ന ഭവതി, യത്നത്വം ന ഭവതി. കൃതിത്വം ന ഭവതി, യത്നത്വം ന ഭവതി. അതः തത്ര വ്യാപാരസാമാന്യ ഏവ ഉച്യത്തെ. തഥാ ച കൃതിഃ യത്നഃ ഇതി വ്യാപാരദ്വയം വ്യാപാരസാമാന്യ ഏവ വർത്തത്തെ. വ്യാപാരശ്ച കേന സിദ്ധ്യതി? ധാത്വർത്ഥത്വേന സിദ്ധ്യതി. വ്യാപാരശ്ച ധാത്വർത്ഥത്വേന സിദ്ധ്യതി. തഥാ ച ധാത്വർത്ഥത്വേന ഗതാർത്ഥത്വാത് കൃതിഃ വസ്തുതഃ കസ്യ അർത്ഥോ ന ഭവതി. തിവാദിപ്രത്യയാനാം അർത്ഥോ ന ഭവതി ഇതി അത്ര ഉക്തം ഭവതി. കിഞ്ച യത്നോപി വ്യാപാരസാമാന്യം ഉക്തം. ധാതുദേവ ലഭ്യത്തെ. കുതഃ ധാതുദേവ ലഭ്യത്തെ? ഫലവ്യാപാരയോः ധാതുः ഇത്യുക്തത്വാത് യഥാ ഫലം ധാത്വർത്ഥഃ തദ്വത് വ്യാപാരോപി ധാത്വർത്ഥ ഏവ ഭവതി. ധാതുദേവ ലഭ്യത്തെ. स्थालिस्थे यत्ने पचिना कथ्यमाने स्थालीभजति इति कारगे इति सूत्र. कारगे इत्यधिकारसूत्रे भाष्यप्रयोगाद् अनन्यलभ्यत्वात् अन्यलभ्यत्वात् प्रकरणम् उक्तमेव. अन्यलभ्यत्वं. कुतः अन्यलभ्यत्वं? कृतिः रूप अर्थः केन धातुना सिद्धम्. अतः अन्य लभ्यत्वात् इत्युच्यते. कृतिः यत्नः व्यापारः सर्वेपि व्यापारसामान्ये वर्तन्ते. एवञ्च व्यापाररूपार्थः फलव्यापारयोः धातुः इति धात्वर्थत्वेन सिद्धः इति तस्य अन्यलभ्यत्वम्. अतः कृतेः किं नास्ति? प्रत्ययलभ्यत्वं नास्ति, तिङ् प्रत्ययलभ्यत्वं नास्ति. अतः तिङ् प्रत्ययस्य अर्थः कृतिः. तिङ् प्रत्ययस्य अर्थः न कर्तुः न कर्ता अपि तु कृतिः इति यद् नैयायिकोक्तं तद् न उपपन्नम् इति. अथ इदानीं द्वितीयो भागः. तत्र किमुक्तं? कृतिः धात्वर्थः, तदनन्तरं कृतिः आख्यातार्थः. तत्र आख्यातार्थे कृतौ धात्वर्थ फलं व्यापारं च विशेषणत्वेन अन्वेति इत्युक्तं. तस्य निरासः इदानीं वक्तव्यः. कृतौ प्रत्ययार्थभूते कृतौ धात्वर्थफलस्य व्यापारस्य च विशेषणतया अन्वयः इत्युक्तं. तस्य निरासः क्रियते. आख्यातार्थे धात्वर्थो विशेषणम् इत्यस्य निराकरणम् अवशिष्यते. तथा हि प्रकृत्यर्थप्रत्ययार्थयोः सहार्थत्वे प्रत्ययार्थस्यैव प्राधान्यम् इति उत्सर्गः. कुतः? प्रत्ययस्य प्रत्ययार्थे प्रकृत्यर्थस्य धात्वर्थस्य फलस्य व्यापारस्य च विशेषणतया अन्वयः इत्युक्तं. कुतः? प्रकृत्यर्थप्रत्ययार्थयोः सहार्थत्वे प्रत्ययार्थस्यैव प्राधान्यम् इत्युक्तत्वात्. अत्र प्रत्ययार्थः तिबादि प्रत्ययार्थः आख्यातप्रत्ययार्थः कृतिः, तस्य प्राधान्यं. प्रकृत्यर्थः धातोरर्थः फलं व्यापारश्च तयोः अप्राधान्यम्. अतः प्रत्ययार्थस्यैव प्राधान्यात् तत्र विशेषणतया प्रकृत्यर्थः धात्वर्थः फलं व्यापारं च अन्वेति इत्यर्थः उक्तः. तत्रापि अभिप्रायव्यत्यासः वर्तते इति.
തത് ഉത്സർഗഃ സഹ നിയമഃ ഔത്സർഗികഃ. പ്രധാനപ്രത്യാർത്ഥയോः സഹാർത്ഥത്വേ പ്രത്യയാർത്ഥസ്യ പ്രാധാന്യം ഇത്യേതത് ഉത്സർഗഃ ഔത്സർഗികः ഭവതി. തഥാ ച തസ്യ അപവാദः വർത്തते. അപവാദः പശ്ചാത് വക്ഷ്യते. ഇദാനീം തു അന്യത് കാര്യമുച്യത്തെ. ഉത്സർഗഃ പാചകः ഔപഗവः ഇത്യുദാഹരണം. പാകക്രിയാശ്രയः ഉപഗുസംബന്ധ്യഭിന്ന ആപത്യം ഇതി പ്രത്യയാർത്ഥസ്യ പ്രാധാന്യം തയോരർത്ഥേ. സഹ ഉത്സർഗ ഏവ ഉച്യത്തെ. ഔപഗവः പാചകः ഔപഗവः പാചകः ഔപഗവः ഇതി ഉദാഹരണം. തത്ര പാചകः ഇത്യുക്തൗ പജ് ധാതു തസ്യ കർത്ത തസ്യ ഫലം വ്യാപാരസ്യ അർത്ഥഃ. കർത്തരികൃത്ത് ഇത്യുക്തത്വാത് കർത്ത കൃത്ത് പ്രത്യയസ്യ അർത്ഥഃ. പാചകः നുൽത്രജൗ ഇതി സൂത്രേണ നുല് പ്രത്യയെ യുവോരനാഗോ ഇതി സൂത്രേണ അകാദേശേ പാചകः ഇതി രൂപം. പച് ധാതോः നുൽത്രജൗ ഇതി സൂത്രേണ കർത്തരികൃത്ത ഇതി അധികാരെ നുൽത്രജൗ ഇതി സൂത്രേണ നുല് പ്രത്യയെ തസ്യ യുവോരനാഗോ ഇതി സൂത്രേണ അകാദേശേ പാചകः ഇതി രൂപം. തഥാ ച തത്ര പാചകः ഇത്യത്ര പാകകർത്തുः പ്രാധാന്യം. പാകകർത്ത ഏവ പാചകശബ്ദേന ഉച്യത്തെ. പാകകർത്തുः പ്രാധാന്യം. കർത്ത ച അത്ര പ്രത്യയാർത്ഥഃ. നുല് പ്രത്യയസ്യ അർത്ഥഃ പാകകർത്ത ഇതി. തഥാ ച തത്ര പ്രകൃതിപ്രത്യയാർത്ഥയോः സഹാർത്ഥത്വേ കസ്യൈവ പ്രാധാന്യം ഭവതി. പ്രത്യയാർത്ഥസ്യൈവ പ്രാധാന്യം ഭവതി. പ്രത്യയാർത്ഥഃ തത്ര കർത്ത കർത്തുः ഏവ പ്രാധാന്യം ഭവതി. പാചകः ഇത്യുക്തൗ. തദ്വത് ഔപഗവः ഉപഗോः അപത്യം പുമാൻ ഔപഗവः ഇത്യുച്യത്തെ. ഉപഗോः അപത്യം പുമാൻ ഔപഗവः. ഉപഗുശബ്ദാത് തസ്യാപത്യമിത്യർത്ഥേ അണ്ണ് പ്രത്യയः ആദിവൃത്തിः ഇത്യാദികം. ഔപഗവः ഇതി അണ്ണ് പ്രത്യയः ആദിവൃത്തിः ഉപഗുശബ്ദേ ഗുണः അവാദേശः ഔപഗവः ഇതി രൂപം. തത്ര ച ഉപഗു ഇതി പ്രകൃത്യർത്ഥഃ. ഉപഗു വ്യക്തിഃ പ്രകൃത്യർത്ഥഃ. ആപത്യം ഇതി തസ്യാപത്യം ഇതി വിഹിതസ്യ അണ്ണ് പ്രത്യയസ്യ അർത്ഥഃ. തസ്യാപത്യം ഇതി സൂത്രേണ അണ്ണ് പ്രത്യയഃ വിഹിതഃ. തസ്യ അണ്ണ് പ്രത്യയസ്യ അർത്ഥ ഏവ ആപത്യം ഇതി. തത്രാപി തസ്യ പ്രത്യയസ്യ പ്രത്യാർത്ഥസ്യൈവ പ്രാധാന്യം. ഉപഗോः അപത്യമേവ ഭവതി ഔപഗവः. ഔപഗവः ഇത്യുക്തौ കസ്യ പ്രതീതിः അപത്യസ്യൈവ പ്രതീതിः ഭവതി. അतः തത്രാപി പ്രത്യയാർത്ഥസ്യ പ്രാധാന്യം വർത്തते. एवं च उत्सर्गेण ഔത്സർഗികः ഏതാദൃശ അർത്ഥബോധः പ്രകൃത്യർത്ഥപ്രത്യയോർത്ഥയോः സഹാർത്ഥത്വേ പ്രത്യയാർത്ഥസ്യ പ്രാധാന്യം. പാചകः ഇത്യത്ര പാകകർത്തുः एव പ്രാധാന്യം ദൃശ്യത്തെ. ഉപഗോരപത്യം ഔപഗവः ഇത്യത്ര അപത്യസ്യൈവ പ്രാധാന്യം ദൃശ്യത്തെ ഇതി. തത്ര അപവാദः വർത്തते ഇതി വക്തവ്യം. തതഃ പൂർവം തത്രാപി പ്രത്യയവാച്യസ്യൈവാർത്ഥസ്യ പ്രാധാന്യം. പ്രത്യയവാച്യസ്യൈവാർത്ഥസ്യ പ്രാധാന്യം. കദാചിത് അത്ര അർത്ഥഃ പ്രത്യയവാച്യഃ സ്യാത്. കദാചിത് തു പ്രത്യയദ്യോത്യഃ സ്യാത്. പ്രത്യയസ്യ അർത്ഥഃ വർത്തते. താദൃശ പ്രത്യയാർത്ഥഃ കദാചിത് വാച്യഃ സ്യാത് കദാചിത് തു ദ്യോത്യഃ സ്യാത്. അത്ര ഉക്ത ഉദാഹരണയോः പാചകः ഔപഗവः ഇത്യാദൗ തത്ര പ്രത്യയാർത്ഥः കർത്ത കർത്തരികൃത്ത് ഇതി അധികാരാത് കർത്ത പ്രത്യയസ്യ വാച്യ ഏവ അർത്ഥഃ. കൃത്തപ്രത്യയാനാം വാച്യ ഏവ അർത്ഥഃ കർത്ത. തസ്യാപത്യം ഇത്യധികാരാത് അപത്യപ്രത്യയോപി വാച്യ ഏവ തത്ര അർത്ഥഃ. അപത്യപ്രത്യയസ്യ അർത്ഥഃ അപത്യം ഇത്യേതാദൃശः അർത്ഥः വാച്യ ഏവ ഭവതി. യത്ര തോ അർത്ഥഃ
यत्र तु अर्थः द्योतकः भवति, द्योत्यः अर्थः न द्योतकः, द्योत्यः अर्थः भवति, तत्र तु प्रत्ययार्थस्य प्राधान्यं नास्ति इत्युच्यते। तत्र अजा इति उदाहरणम् उच्यते। यथा अजा इत्यत्र स्त्रीत्वविशिष्ट पशुविशेष इति बोधः। अजा इत्युक्तौ अजः पशुविशेषः, तत्र तत्र स्त्रीत्वविशिष्ट पशुविशेषजातिः। अजा शब्दात् स्त्रीत्वविशिष्टः, स्त्रीत्वस्य विशेषणत्वेन भानं, पशुत्वविशेषस्य तु विशेष्यत्वेन भानम्। अजः नाम पशुविशेषः, पशुविशेषस्य विशेष्यतया अजत्वस्य च स्त्रीत्वस्य च विशेषणतया भानं। कुतः? तत्र स्त्रीत्वं न टापादिप्रत्ययानां वाच्यत्वं नास्ति। टापादिप्रत्ययानां तत्र वाच्यता नास्ति। तत्र अजाद्यतष्टाप् इति सूत्रम्। अजाद्यतष्टाप् इति सूत्रस्य अर्थः एवमुच्यते। अजादीनाम् अजन्तस्य च वाच्यं यद् स्त्रीत्वं तत्र द्योत्ये टाप् स्यात् इति। अजादीनाम् अजन्तस्य च वाच्यं यद् स्त्रीत्वं तत्र द्योत्ये टाप् स्यात्। तथा च वाच्यं स्त्रीत्वं वाच्यं किं भवति? तत्र अजादीनाम् अकारान्तस्य च प्रकृतिवाच्यमेव भवति स्त्रीत्वं। प्रकृत्या अजादिप्रकृतिः आकारान्तप्रकृतिः तादृशप्रकृतिभिः वाच्यं भवति स्त्रीत्वं। तत्र द्योत्ये टाप् स्यात्। तथा च टापः द्योतकत्वमेव वर्तते। टापः द्योतकत्वमेव वर्तते। स्त्रीत्वरूपार्थस्तु प्रकृतिवाच्यः भवति। तथा च तत्र कस्य प्राधान्यं नास्ति, प्रत्ययार्थस्य प्राधान्यं नास्ति। तत्र स्त्रीत्वं द्योत्यमेव इति टाप् प्रत्ययं स्त्रीत्वे द्योत्ये टाप् स्यात् इति टाप् प्रत्ययः द्योतकः। टाप् प्रत्ययः स्त्रीत्वस्य द्योतकः भवति। वाचकः तु प्रकृतिरेव भवति। अतः तत्र स्त्रीत्वस्य विशेषणं नास्ति। स्त्रीत्वस्य विशेषणत्व अभावात् स्त्रीत्वविशिष्ट पशुविशेषजातिः, अन्यथा पशुत्वविशेष स्त्रीजातिः इत्यादिरूपेण अर्थः स्यात्। अतः अत्र स्त्रीत्वस्य किं नास्ति? विशेष्यत्वं नास्ति। स्त्रीत्वं विशेषणत्वेनैव बुध्यते इति। यथा अजा इत्यत्र स्त्रीत्वविशिष्ट पशुविशेषः इति बोधः। तदनन्तरम् अपवादत्वम् उच्यते। तस्य उत्सर्गस्य प्रकृतिप्रत्ययार्थौ सः अर्थं ब्रूयात्। सः अर्थं तत्र प्रत्ययार्थस्यैव प्राधान्यम् इति औत्सर्गिकस्य व्युत्पत्तेः अपवादः वर्तते। तस्य उत्सर्गस्य भावप्रधानमाख्यातं सत्वप्रधानानि नामानि इति यास्कवचनम् अपवादः। भावप्रधानमाख्यातं सत्वप्रधानानि नामानि इति यास्कवचनं निरुक्तकारवचनं तत्र अपवादं भवति। तिङ् अत्र भावप्रधानम् आख्यातं, भावप्रधानः भावः प्रधानं यस्य भावप्रधानः तिङ् भावप्रधानः भवति। भावप्रधानम् आख्यातं तिङन्तं, न केवलं तिङ्, आख्यातं तिङन्तं भावप्रधानं भवति। भावः प्रधानं यस्य सः भावप्रधानः। एवञ्च तिङ्विषये तिङन्तविषये तत्र तिङन्तविषये आख्यानविषये भावस्य क्रियायाः एव प्राधान्यं। भावस्य क्रियायाः एव प्राधान्यं। भावः धात्वर्थः क्रिया, तादृशक्रियायाः एव प्राधान्यं, न तु प्रत्ययार्थस्य प्राधान्यम् इति। प्रत्ययार्थस्य तत्र प्राधान्यं नास्ति। आख्यातं
तिङन्तं भावप्रधानमेव भवति। भावशब्दस्य धात्वर्थः क्रिया इत्येव अर्थः। तथा च क्रियाप्रधानं भवति न तु आख्यातं क्रियाप्रधानं भवति न तु प्रत्ययार्थप्रधानं। प्रत्ययार्थप्रधानम् अत्र न भवति इति। तथा च तद् अपवादः भवति। कस्य अपवादः भवति? प्रत्ययार्थस्य प्राधान्यम् इत्यस्य अपवादः भवति। प्रत्ययार्थः प्रधानम् इत्युक्तं, तस्य अपवादः भवति। क्रियाप्रधानमेव भवति, प्रकृत्यर्थप्रधानमेव भवति। प्रकृतिधातुः प्रकृत्यर्थप्रधानमेव भवति, धात्वर्थप्रधानमेव भवति, न तु प्रत्ययार्थप्रधानम् इति। तेन आख्याते तिङन्ते क्रियायाः एव प्राधान्यम् उक्तमेव। तेन आख्याते तिङन्ते क्रियायाः एव प्राधान्यं शाब्दबोधे न प्रत्ययार्थस्येति बोध्यं। प्रत्ययार्थस्य प्राधान्यं नास्ति, क्रियायाः एव प्राधान्यम् अस्ति। क्रियायाः प्राधान्यात् पूर्वमेव उक्तम्। अनेन वचनप्रामाण्यात् वैयाकरणानां व्यापारमुख्यविशेषकः बोधः। व्यापारो नाम धात्वर्थः, धात्वर्थस्यैव प्राधान्यं, व्यापारस्यैव प्राधान्यम्। अतः मुख्यविशेषकः बोधः इति। अत्र कृतिः तु प्रत्ययार्थः, तस्य प्राधान्यं नास्ति, अतः प्रथमान्तविशेषकः बोधः न भवति इत्यादिकं पूर्वमेव उक्तं वर्तते। शाब्दबोधे न प्रत्ययार्थस्य इति बोध्यं। तत्रापि नैयायिकानाम् इयमुक्तिः। यत्तु आख्यातपदेन तिङ्मात्रग्रहणं भावप्रधानमित्यत्र षष्ठी तत्पुरुष आश्रयणात् प्रत्ययार्थप्राधान्यम् एव फलति इति। भावप्रधानमाख्यातम् इत्यस्य अत्र उक्तरीत्या किं न सिद्ध्यति? क्रियाप्रधानत्वं न सिद्ध्यति, प्रकृत्यर्थप्रधानत्वं न सिद्ध्यति। भावप्रधानमाख्यातम् इत्यस्यापि किं प्रत्ययप्राधान्यमेव इत्यनेनापि प्रत्ययप्राधान्यमेव सिद्ध्यति इति। कथं प्रत्ययप्राधान्यं सिद्ध्यति? पूर्वं विग्रहः स्वीकृतः, भावः प्रधानं यस्य सः, भावः क्रिया, धात्वर्थः प्रधानं यस्य सः इति। इदानीं तु उच्यते भावस्य प्रधानं भावप्रधानं, भावस्य प्रधानं भावप्रधानं। तत्र प्रधानम् इत्यत्र एकदेशभूते प्राधान्ये प्रत्ययस्य अन्वयः। एकदेशभूते प्राधान्ये तिङ्प्रत्ययस्य अन्वयः। ततः तिङ्प्रत्ययस्य प्राधान्यं सिद्ध्यति। किञ्च तिङ् इत्यस्य न आख्यातमित्यस्य न तिङन्तमित्यर्थः, किन्तु तिङ् इत्येव अर्थः। आख्यातशब्दस्य तिङ् इत्यर्थः, न तु तिङन्तत्वम् उच्यते। भावप्रधानमित्यत्र बहुव्रीहिः नास्ति, भावस्य प्रधानः इत्येव विग्रहः। तत्र प्राधान्ये प्रत्ययस्य अन्वयः भवति। तथा च भावप्रधानमाख्यातम् इत्यनेनापि तिङ्प्रत्ययविषये भावस्य प्राधान्यं भवति, भावस्य व्यापारं भवति, भावस्य प्राधान्यं भवति, प्रत्ययस्य प्राधान्यं भवति। प्राधान्ये प्रत्ययः अन्वेति इत्यतः प्रत्ययस्यैव प्राधान्यं भवति इति। यत्तु आख्यातपदेन तिङ्मात्रग्रहणात् भावप्रधानमित्यत्र षष्ठी तत्पुरुष आश्रयणात् प्रत्ययार्थप्राधान्यमेव फलति। भावप्रधानमाख्यातमित्यनेन प्रत्ययार्थप्राधान्यमेव भवति। एवं च प्रत्ययार्थस्य आख्यातार्थस्य प्रधानत्वस्वीकारेऽपि नैयायिकमतेऽपि दोषः नास्ति इत्यायातम्। इति चेत् तन्न आख्यातमाख्यातेन क्रियासाधत्ये इति सूत्रे आख्यातपदेन तिङन्तस्यैव ग्रहणात् प्रचोदयादीनि यथोपदिष्टम् इति गणसूत्रं। तस्मिन् गणसूत्रे प्रचोदयादीनि यथोपदिष्टं तत्र विद्यमानं गणसूत्रं भवति आख्यातमाख्यातेन क्रियासाधत्ये इति। प्रचोदयादीनि यथोपदिष्टमिति सूत्रे वर्तमानं
तत् सूत्रे वर्तमानं गणसूत्रं भवति। आख्यातम् आख्यातेन क्रियासाधत्ये, क्रियासाधत्ये गम्यमाने क्रियायाः साधत्यं सततभावः एवं क्रियायाः साधत्ये गम्यमाने तिङन्तं तिङन्तेन समस्यते इत्यर्थः। तिङन्तं तिङन्तेन समस्यते। पिबद खादद खादद मोदद इत्यादि तत्र उदाहरणम् उच्यते। पिबद खादद पिबद खादद इत्यनयोः तिङन्तयोः परस्परं समासः। खादद मोदद इत्यनयोः तिङन्तयोः परस्परं समासः अनेन सूत्रेण उच्यते। तादृशसूत्ररीत्या तिङ् प्रत्ययस्य आख्यातशब्दस्य तिङ् इत्यर्थः नास्ति, तिङन्तम् इत्येव अर्थः। कुतः? यदि आख्यातार्थः केवल तिङ् इत्युच्यते तर्हि तिङः अर्थवत्वं नास्ति, केवल तिङः पदत्वं नास्ति। केवल तिङः पदत्व अभावात् तस्य समासोऽपि न भवति। केवलं तिङ् प्रत्ययः आख्यातशब्देन यदि केवलं तिङ् प्रत्ययः गृह्यते तर्हि तस्य अर्थवत्व अभावात् तस्य पदत्व अभावात् समासः न भवति। एवञ्च तत्र तिङन्तम् इत्येव अर्थो वक्तव्यः। तिङन्तं तिङन्तेन समस्यते। आख्यातम् आख्यातेन इति सूत्रम्। आख्यातम् आख्यातेन समस्यते। तत्र आख्यातशब्दस्य तिङन्तम् इत्यर्थस्वीकारे एव तिङन्तं तिङन्तेन समस्यते। खादद मोदद इति उदाहरणम् इति च वक्तुं शक्यते। एवञ्च तिङ् इत्यये आख्यातमित्यनेन न केवलं तिङः ग्रहणम् अपि तु तिङन्तस्यैव ग्रहणम्। तत्र भावप्रधानम् इत्यत्र च भावः प्रधानं यस्य भावः क्रिया धात्वर्थः प्रधानं यस्य इत्यर्थश्च वक्तव्यः इति आख्यातस्य कुत्रैव शक्तिः कर्तरि एव शक्तिः। तथा कर्तुः न प्रत्ययार्थस्य प्राधान्यं नास्ति इति च समर्थितम्। एवञ्च कथं प्रत्ययार्थस्य प्राधान्यं कथमुक्तं? प्रकृत्यर्थप्रत्ययार्थयोः इति न्यायेन प्रत्ययार्थस्य प्राधान्यम् उक्तम्। अतः प्रत्ययार्थे धात्वर्थः विशेषणत्वेन अन्वेति इति च उक्तम्। इदानीम् अस्माभिरुच्यते प्रत्ययार्थस्य प्राधान्यम् इत्येतत् औत्सर्गिकः, तस्य अपवादः वर्तते। प्रत्ययार्थस्य प्राधान्यमिति स्वीकारेऽपि प्रत्ययार्थः यदि वाच्यः तर्हि तत्रैव प्राधान्यं। प्रत्ययार्थस्य द्योतकत्वे तु प्राधान्यं नास्ति इति अजा इति उदाहरणप्रदर्शनेन उक्तं। तदनन्तरम् अयं नियमः उत्सर्गः इत्युक्त्वा अपवादत्वम् उच्यते। कः अपवादः? अत्र अपवादः उक्तः भावप्रधानमाख्यातं सत्त्वप्रधानानि नामानि। भावप्रधानमाख्यातम् इत्युक्तत्वात् तत्र बहुव्रीहिसमासस्वीकारात् आख्यातशब्दस्य तिङन्तः इत्यर्थस्वीकारात् च प्रत्यर्थस्य प्राधान्यं नास्ति, प्रकृत्यर्थस्यैव प्राधान्यं। तथा च प्रत्ययार्थस्य प्राधान्यात् प्रकृत्यर्थः तत्र विशेषणत्वेन अन्वेति इत्येतत् न युज्यते। प्रत्ययार्थस्य प्राधान्यात् प्रकृत्यर्थस्य तत्र विशेषणतया अन्वयः इत्येतत् न उपपद्यते। तथा च द्वितीयभागोऽपि परित्यक्तः। प्रत्ययार्थस्य प्राधान्यं तत्र प्रकृत्यर्थः विशेषणतया अन्वेति इति द्वितीयभागः, तस्यापि तिरस्कारः कृतः। तदनन्तरं प्रथमान्तमुख्यविशेषकबोधः। तथा च यत्नः प्रत्ययार्थः तत्र प्रकृत्यर्थः विशेषणतया अन्वेति, प्रथमान्तविशेषकः बोधः इति त्रीणि कार्याणि तैः उक्तानि। तत्र प्रत्ययस्य प्राधान्यं निरस्तं,
द्वितीयमपि निरस्तम्. इदानीं किं निरसनीयं वर्तते? प्रथमान्तमुख्यविशेषकः बोधः इति. तदत्र प्रतिपाद्यते. प्रथमान्तमुख्यविशेषको बोधस्तावत् तार्किकमते इति निराकर्तुम् अवशिष्यते. तार्किकमते प्रथमान्तमुख्यविशेषकः बोधः, प्रथमान्तमुख्यविशेषकः बोधः इति तत्र वर्तते. तद् निराकर्तुम् अवशिष्यते. तथा हि शाब्दिकमते पश्यमृगो धावति इत्यादौ मृगकर्तृकं धावनं दृश्यक्रियायाः कर्म प्राधान्यं दृश्यक्रियैव. तथा च मृगकर्तृकधावनकर्मकं प्रेरणाविषयीभूतं त्वत्कर्तृकं दर्शनम् इति बोधः. पश्यमृगो धावति इत्यस्य वैयाकरणानां मते कथं बोधः इत्युच्यते. कथं बोधः? मृगकर्तृकधावनकर्मकं प्रेरणाविषयीभूतं त्वत्कर्तृकं दर्शनम् इति बोधः. तथा च पश्य इत्युच्यते. पश्य इत्युक्तौ किं द्रष्टव्यम् इति आकाङ्क्षा जायते. तादृश आकाङ्क्षायाम् उच्यते मृगो धावति इति. किं दर्शनीयं वर्तते, किं द्रष्टव्यं वर्तते इति संशये तत्र उच्यते मृगो धावति इति. तथा च मृगो धावति इत्येतत् मृगकर्तृकधावनं दृश्यक्रियायाम् अन्वेति. मृगकर्तृकधावनं कर्मत्वेन कुत्र अन्वेति? दृश्यक्रियायाम् अन्वेति. मृगकर्तृकधावनस्य दृश्यक्रियायां कर्मत्वेन अन्वयात् मृगकर्तृकधावनं पश्य इत्यर्थबोधः. मृगकर्तृकधावनं पश्य इति. पुनः किम् आवश्यकं? प्रेरणाविषयीभूतं पश्य इति लोडन्तं रूपम्. लोडः तु लोट् लकारस्य तु अत्र प्रेरणा वर्तते. अतः प्रेरणा विषयीभूतम् इत्युक्तं. प्रेरणाविषयीभूतम् इत्युक्तं. पश्य इति मध्यमपुरुष एकवचनप्रयोगात् त्वम् इति कर्ता सिद्ध्यति. त्वम् इति कर्ता सिद्ध्यति. तथा च पश्य इति लोडन्तस्य प्रेरणारूपः अर्थः वर्तते. पश्य इति मध्यमपुरुष एकवचनप्रयोगात् त्वम् इति कर्ता सिद्ध्यति. तथा च मृगकर्तृकधावनकर्मकं प्रेरणाविषयीभूतं लोड् प्रयोगात् प्रेरणाविषयीभूतं त्वत्कर्तृकं त्वदिति सिद्ध्यति मध्यमपुरुषप्रयोगात् त्वत्कर्तृकं दर्शनम् इति बोधः. तथा च तत्र कस्य प्राधान्यं? दर्शनस्यैव प्राधान्यं. दर्शनस्य क्रियायाः एव प्राधान्यं. तदेव पूर्वमुक्तं. शाब्दिकमते पश्य मृगो धावति इत्यादौ मृगकर्तृकं धावनं दृश्यक्रियायाः कर्म. मृगकर्तृकं धावनं दृश्यक्रियायाः कर्म. तद् कथमुक्तं? पश्य इत्युच्यते. पश्य इत्युक्तौ किम् इति प्रश्ने मृगो धावति इति उच्यते. तथा च मृगकर्तृकं धावनं तत्र वर्तते. मृगकर्तृकं धावनं दृश्यक्रियायां विशेषणत्वेन अन्वेति. क्रियायाः विशेषणत्वेन अन्वये तत्र कर्म भवति. प्रधानं दृश्यक्रिया एव. दृश्यक्रियायाः प्राधान्यात् किमुक्तं? दर्शनम् इति बोधः. दर्शनं कीदृशं दर्शनं? त्वत्कर्तृकं दर्शनं. त्वत्कर्तृकं कीदृशं दर्शनं? विषये प्रेरणा विषयीभूतं. प्रेरणा विषयीभूतमिति कथं सिद्धं? लोट् प्रयोगात् सिद्धम्. एवं सर्वप्रकारेण कथमर्थः सिद्ध्यति? मृगकर्तृकं यत् धावनं मृगो धावति त्वं पश्य इति. मृगो धावति त्वं पश्य. तथा च मृगकर्तृकं यद् धावनं तादृशधावनकर्मकं प्रेरणाविषयीभूतं त्वत्कर्तृकं दर्शनम् इति वाक्यार्थबोधः भवति.
തത്ര ദർശനസ്യൈവ പ്രാധാന്യം. ദർശനസ്യൈവ പ്രാധാന്യം തദേവ നൈയായികമതാത് ഭേദഃ ഉച്യത്തെ. ദൃശ്യക്ക് പ്രധാനം ദൃശ്യക്രിയൈവ തഥാ ച മൃഗകർത്തൃക ധാവനകർമ്മകം പ്രേരണാവിഷയീഭൂതം ത്വത്കർത്തൃകം ദർശനമിതി ബോധഃ. തത്ര മൃഗോ ധാവതി ഇത്യത്ര വിശേഷ്യഭൂത ധാവനരൂപ അർത്ഥവാചകസ്യ ധാവതി ഇത്യസ്യ പ്രാതിപദികത്വ അഭാവാത് ന ദ്വിതീയ. ഇതാനും മൃഗകർമ്മക ദർശനം ന അഭിതു മൃഗകർത്തൃക ധാവനകർമ്മകം ദർശനം ഇത്യവ ഉച്യത്തെ. തത്ര വ്യത്യാസഃ ഉച്യത്തെ. തത്ര മൃഗോ ധാവതി ഇത്യത്ര വിശേഷ്യഭൂതധാവനം. ധാവനം ക്രിയ അത്ര വിഷയ പ്രധാനം. തഥാ ച ധാവനം പ്രധാനം. ധാവനെ കർത്താ ഭവതി മൃഗഃ. മൃഗോ ധാവതി ഇത്യത്ര ധാവനം പ്രധാനം. ധാവനേ ച മൃഗഃ കർത്താ ഭവതി. ധാവനസ്യ ധാവനം ച കേന ബോധയതി? ധാവതേതി തിങ്ങന്തേന ബോധയതി. एवञ्च धावनस्य कर्मत्वेपि तद् धावति इति तिङन्तेन बोधयति इत्यतः तत्र द्वितीया प्राप्तिः नास्ति. कर्मत्वेपि द्वितीया प्राप्तिः नास्ति. कर्मत्वेपि नामरूपते एव द्वितीया प्राप्तिः. अत्र तु तिङन्तत्वात् द्वितीया प्राप्तिः नास्ति. तत्र मृगो धावति इत्यत्र विशेषभूतधावनरूपार्थवाचकस्य विशेषरूपधावनरूपार्थबोधकस्य धावनरूपार्थं धावति इति तिङन्तं बोधयति. तादृशबोधकस्य धावति इत्यस्य प्रातिपदिकत्व अभावात् तिङन्तत्वात् प्रातिपदिकत्व अभावात् प्रातिपदिकत्वम् अर्थवत् अधातुरप्रत्यय प्रातिपदिकं धातुं प्रत्ययं प्रत्यान्तं च वर्जयित्वा अत्र तिङन्तत्वात् तिङप्रत्यान्तत्वात् तस्य किं नास्ति? प्रातिपदिकत्वं नास्ति. प्रातिपदिकत्व अभावात् न तस्मात् द्वितीय. कर्मत्वं तु संसर्गमर्यादया भासते. द्वितीया न दृश्यते, द्वितीया नास्ति, द्वितीया न भवति. तस्य प्रातिपदिकत्व अभावात् द्वितीया न भवति. द्वितीया यदि न भवति तर्हि तस्य कर्मत्वं कथं बोध्यते? तण्डुलं पचति इत्युक्तौ तण्डुलस्य कर्मत्वं वर्तते. तण्डुलमिति द्वितीयान्तदर्शनात् तण्डुलस्य कर्मत्वं वर्तते. अत्र तु धावनकर्मत्वं धावति इत्यनेन उच्यते. धावति इत्यस्य प्रातिपदिकत्वं नास्ति, अतः द्वितीया न भवति इत्युक्तं. द्वितीयां विना तस्य कर्मत्वं कथं भवति इति चेत् उक्तं कर्मत्वं तु संसर्गमर्यादया भासते इति. किमत्र संसर्गमर्यादा इति चेत् धावति इति श्रुते किम् इति न पश्य इति श्रुते किमिति जिज्ञासा जायते, किमिति आकाङ्क्षा जायते. तत्र मृगो धावति इत्युच्यते. मृगो धावति पश्य मृगो धावति इत्युक्तौ मृगकर्तृकं धावनं तत्र किं पश्येयं किं द्रष्टव्यम् इति संशये तत्र उच्यते इति आकाङ्क्षायां तत्र उच्यते मृगो धावति इति. तथा च तादृशमृगकर्तृकं धावनमेव तत्र कर्मम्. इयमेव संसर्गमर्यादा इत्युच्यते. ईदृश आकाङ्क्षा एव. पश्य इत्युक्तौ किमिति आकाङ्क्षा जायते, किमिति आकाङ्क्षायां च मृगकर्तृक धावनं तत्र अन्वयति. तदेव संसर्गमर्यादा इत्युच्यते. तादृशसंसर्गमर्यादायाः सत्त्वात् धावति इति तिङन्तत्वेन उक्तेपि तत्र धावनस्य कर्मत्वं वर्तते. धावनस्य कर्मत्वात् पश्य मृगः धावति त्वं पश्य मृगकर्तृकं धावनं पश्य इत्यर्थबोधः सिद्ध्यति. कर्मत्वं तु संसर्गमर्यादया भासते. एवं पचति भवति इत्यत्रापि अत्र संशयः भवति. मृगः धावति इत्युच्यते. मृगः धावति इत्युक्तौ धावनं क्रिया, मृगः
कर्ता इत्यर्थबोधः एव भवति। तयोः कथं परस्परम् अन्वयः मृगकर्तृकं धावनम् इति धावदेति तिङन्तक्रियायाः दर्शनरूपक्रियायां कथम् अन्वयः दर्शनस्य कर्म भवति मृगकर्तृकं धावनं पश्य किं पश्य मृगधावनं पश्य तथा च धावनं दृश्यक्रियायाः विशेषणं भवति दृश्यक्रियायाः कर्म भवति तथा च दृश्यक्रियायाः कथम् अन्यस्य क्रियायाः विशेषणत्वं धावनरूपक्रियायाः कथं विशेषणत्वम् इति चेत् तत्र उच्यते एवं पचति भवति इत्यत्र पचिक्रियाकर्तृका सत्ता इति बोधः मृगकर्तृकं दर्शनं मृगकर्तृकं धावनं पश्य इति वद पचति भवति इत्युच्यते पचति भवति इत्युक्तौ को अर्थः पाकक्रिया भवति इत्यर्थः तत्र भवति इत्युच्यते किं भवति पचति भवति पाचक्रिया भवति तथा च पाकक्रिया भवति क्रियायाः कर्त्री भवति पाकक्रिया पचति क्रियायाः कर्त्री भवति इत्युच्यते तथा च तत्र पचति भवति इति द्वयमपि क्रियापदं तथापि तयोः विशेषणविशेष्यभावेन अन्वयः भवति विशेषविशेषणभावेन अन्वयः भवति तद्वदत्रापि धावति इत्यस्य पश्य इति क्रियायां पश्य इति क्रिया धावतीत्यपि क्रिया तयोः विशेषणविशेष्यभावेन अन्वयः भवति मृगकर्तृकं धावनं पश्य इत्यर्थबोधश्च सिद्ध्यति इति पचिक्रिया भवति क्रियायाः कर्त्री भवति इति यथा उच्यते तत्र द्वयोः क्रिययोः परस्परं विशेषणविशेषभावः भवति तद्वत् अत्रापि द्वयोः क्रिययोः परस्परं विशेषणविशेषभावः भवति अनेकसुबन्धानां यथा क्रियायां विशेषणं भवति इत्यादिकं वक्ष्यते अत्र एवं पचति भवति इत्यत्र पचिक्रियाकर्तृका सत्ता पचिक्रियाकर्तृका सत्ता पचिक्रियाकर्तृकं भवनं पचिक्रियासत्ता भवनमेव वा पचिक्रियाकर्तृका सत्ता पचिक्रियाकर्तृकं भवनं पचिक्रियाकर्तृकं भवनम् इति यथा बोधः भवति तद्वत् अत्रापि द्वयोः क्रिययोः परस्परम् अन्वयः भवति इति पच्य तत्र बोधः पच्यादयः क्रिया भवति क्रियायाः कर्त्र्यो भवन्ति इति भूवादिसूत्रस्थ भाष्यात् भूवादयो धातवः इति सूत्रे भाष्ये पचति भवति इत्युच्यते पचति भवसि इति उच्यते इत्यादिकं कथम् इति आकाङ्क्षायां केयं वाचो युक्तिः पचति भवति इत्यादयः इति भाष्यकारेण उक्तं तत्र समाधानरूपेण इदमुक्तं पचत्यादयः क्रियायाः भवति क्रियायाः कर्त्र्यो भवन्ति पचति पचतः पचन्ति इत्यादि तत्र पचति भवति इत्यादि प्रयोगे वर्तते तत्र पचत्यादयः क्रियाः भवति क्रियायाः कर्त्र्यो भवन्ति तथा इति तत्र भुवादयो धातवः इति सूत्रे उक्तं तद्वत् अत्रापि इति पच्यादयः क्रियाः भवति क्रियायाः कर्त्र्यो भवन्ति इति भुवादिसूत्रस्थ भाष्यात् उक्तं च हरिणा सुबन्धं हि यथा अनेकं तिङन्तस्य विशेषणं तथा तिङन्तमप्याहुः तिङन्तस्य विशेषणम् इति सुबन्धं हि यथा अनेकं सुबन्धं यथा तिङन्तस्य विशेषणं भवति अनेकसुबन्धं यथा तिङन्तस्य विशेषणं भवति तद्वत् तिङन्तमपि तिङन्तस्य विशेषणं भवति इति देवदत्तः स्थाल्यां येधसा तण्डुलं पचति इत्युच्यते देवदत्तः स्थाल्यां येधसा तण्डुलं पचति तत्र पचति इति क्रिया पचति इति क्रियायां देवदत्तः कर्तृत्वेन अन्वयति सुबन्धं
ദേവദത്തः കർത്തൃത്വേന അന്വേതി. തണ്ടുലः കർമ്മത്വേന അന്വേതി. ഏധസ കരണത്വേന അന്വേതി. സ്ഥാല്യാം അധികരണത്വേന അന്വേതി. തത്ര കർത്തൃകർമ്മദ്വാരാ അനുകൂലത്വം തത്ര ആധാരത്വേന അന്വേതി. ഏവം യഥാ അനേകസുബന്ധം ഏകസ്യാം ക്രിയായാം ഏകസ്മിൻ തിങ്ങന്തേ അന്വേതി തദ്വത് വിശേഷണത്വേന അന്വേതി തദ്വത്. തഥാ ച ഈദൃശാർത്ഥഃ ദേവദത്തകർത്തൃകപാകः स्थाल्यधिकरणपाकः इत्याद्यर्थः विशेषणत्वेन सिद्ध्यति. तद्वत् क्रियापि क्रियायां विशेषणं भवति. तथा तिङन्तमप्याहुः तिङन्तस्य विशेषणं तथा तिङन्तमपि तिङन्तस्य विशेषणं भवति. तिङन्तमपि तिङन्तस्य विशेषणं भवति. पचति क्रिया भवति क्रियायाः विशेषणं भवति. धावनक्रिया दर्शनक्रियायाः विशेषणं भवति. अतः अत्र दर्शनक्रिया मुख्यं भवति. दर्शनक्रिया मुख्यं भवति. मुख्य व्यापारविशेषः शाब्दबोधश्च भवति. ततः पश्चात् उच्यते.